अच्छा अपनी क्लास करते हैं साथ में भी हाँ हाँ उनके द्वात्रिंशत् प्रकाराः प्रदर्शिताः। तत् संक्षेपेण किञ्चित् दर्शय। दिङ्मात्रं यथा दिग्दर्शनार्थं तावदेव उच्यते। स्निग्धश्यामलकान्तिलिप्तवियतो वेल्यद्बलाकाघनाः वाताः शीकरिणः पयोदसुहृदाम् आनन्दकेकाः कलाः कामं सन्तु दृढं कठोरहृदयो रामोऽस्मि सर्वं सहे वैदेही तु कथं भविष्यति हा देवी धीरा भव। हनुमन्नाटकम् इति किञ्चित् नाटकमस्ति। हनुमान् इत्येव कश्चन कविः सः तत् नाटकं कृतवान्। हनुमन्नाटकम् इति बहु प्रसिद्धं। तत्र रमणीयाः श्लोकाः, प्रायः सर्वे श्लोकाः अतिरमणीयाः। तत्र न्यक्कारो ह्ययमेव मे यदरयः इति श्लोकः तत्रत्यैव भवति। अयमपि तत्रत्य एव। स्निग्धश्यामलकान्तिलिप्तवियतो वेल्लद्बलाकाघनाः वाताः शीकरिणः पयोदसुहृदाम् आनन्दकेकाः कलाः कामं सन्तु दृढं कठोरहृदयो रामोऽस्मि सर्वं सहे वैदेही तु कथं भविष्यति हा देवी धीरा भव। पृथिवीं प्रति रामस्य इदं वचनं। पृथिवी भूमिं प्रति रामस्य इदं वचनमस्ति। प्रकरणं तथा अस्ति। वालिनः मरणानन्तरं वृष्टिकालः प्रारब्धः। ततः परं सीतायाः अन्वेषणं न शक्यते इति निर्णयः स्वीकृतः। वृष्टिकालः महान् भवति, महती वृष्टिर्भवति, तदा अन्वेषणकार्यं सुष्ठु न सम्भवति इति कारणात् वृष्टिकालसमाप्तेः परं सीदि सीतान्वेषणकार्यं करिष्यामः इति निर्णयः तैः स्वीकृतः। वानरैः श्रीरामादिभिश्च। तो हि पूर्वं तथैव अस्ति खलु। वालिनं हत्वा अहं त्वां मोचयित्वा तव भार्यां दापयामि इत्युक्तवान् रामः। इदानीं ऋणमोचनार्थं तेन प्रत्युपकारः कर्तव्यः अस्ति। केन? सुग्रीवेण किं कर्तव्यमस्ति इदानीं? सीतायाः अन्वेषणं कृत्वा सा दापनीया अस्ति। अन्वेषणकार्यमिदानीं प्रारम्भणीयमस्ति। रामः उक्तः इदानीं वृष्टिकालः अस्ति, न भवति इति रामेण उक्तः। तदा 4 मासाः तथैव यापिताः। सुग्रीवस्य किष्किन्धाराज्यमिदस्ति। तस्मिन् राज्ये एव किञ्चित् दूरे ततः एव प्रस्रवणपर्वतः इत्यस्ति। प्रस्रवणशैलः। प्रस्रवणशैले कस्यांश्चित् गुहायां रामः लक्ष्मणश्च आस्ताम्। गुहायां किष्किन्धासाम्राज्ये नासन्। यतोहि तत्र कैकेयी तथा एव उक्तवती खलु, मुनिवत् वने वासः कर्तव्यः 14 वर्षपर्यन्तम्। तस्मात् तथैव तिष्ठति। अन्यथा सुग्रीवस्य साम्राज्ये एव किञ्चित् AC रूम् प्रदातुं शक्यमासीत्, किन्तु तथा स्वीकारे तत्र धर्मः बाधकः भवति। प्रस्रवणशैले गुहायां रामः आसीत्। एतत् प्रकरणं भवद्भिः रामायणग्रन्थे पठनीयम्। रामः लक्ष्मणश्च तूष्णीं तिष्ठतः गुहायां 4 मासपर्यन्तम्। तत्र वृष्टिकालवर्णनं, मेघवर्णनम् एकैकमपि बहु रमणीयम्। तदा रामस्य किं भवति?
विरहपीडा भवति। सीता नास्ति, तस्याः स्मरणेन एषः पीडितः भवति, विरहपीडितः भवति। विरहपीडितः रामः भूमिम् एवं वदति, भूमिम् उद्दिश्य एवं वदति। हनुमन्नाटके तस्मिन् प्रसंगे इदं पद्यमस्ति। रामः वदति स्निग्धश्यामलकान्तिलिप्तवियतः वेल्लद्बलाकाः घनाः आकाशं पश्यति राम। घनाः नाम मेघाः, ते वेल्लद्बलाकाः। वेल्लन्तः नाम संगमं कुर्वाणाः, संयोगं कुर्वाणाः। वेल्लति नाम संयोगं करोति। इंग्लिश मध्ये मिंगल इत्युच्यते खलु, मेलनं। वेल्लन्तः बलाकाः येन सह। बलाका नाम ज्ञायते खलु, बलाका नाम बकपक्षी। बलाका वेल्लद्बलाकाः गणाः। संयुज्यमान बलाकपक्षियुक्ताः मेघाः। मेघः यदा आकाशे एवं गच्छति, कृष्णमेघः, तदा बकपक्षिणः अपि तत्रैव उड्डयनं कुर्वन्ति पार्श्वे। तस्मात् वेल्लद्बलाकाः घनाः इति चित्रणं बहु रमणीयमस्ति। वेल्लद्बलाकाः मेघाः। अपि च कीदृशाः ते? स्निग्धश्यामलकान्तिलिप्तवियतः। स्निग्धं नाम अति स्मूथ, श्यामलं नाम कृष्णवर्ण। तस्य किमुच्यते अस्माभिः? स्निग्धं नाम एवम् अर्थः, बहु स्मूथ एवं भवति खलु, रफ् न भवति, एतत् बहु स्मूथ जातं, बहु नैस् कृतमस्ति एव, तदेव स्निग्धम् इत्युच्यते। स्निग्धश्यामलकान्तिः, स्निग्धा श्यामला च कान्तिः, स्निग्धश्यामलकान्तिः। रफ् कान्तिः नास्ति तत्र। महिषादीनां रफ् भवति खलु, श्यामलकान्तिः अपि बहु रफ् अस्ति। स्निग्धश्यामलकान्तिभिः लिप्ता वियत् यैः ते। यैः वियत् नाम आकाशः। वियत् शब्दः स्त्रीलिङ्गी। वियत् आकाशः लिप्तः यैः मेघैः। यैः मेघैः आकाशः स्निग्धश्यामलवर्णेन लिप्तः। आकाशः कृष्णवर्णतया दृश्यते स्म। तत् रामः कथयति, मेघैः स्निग्धश्यामलवर्णद्वारा आकाशः लिप्तः। स्निग्धश्यामलकान्तिलिप्तवियतः मेघाः। बहुव्रीहि समासः। स्निग्धा च श्यामला च असौ कान्तिः स्निग्धश्यामलकान्तिः। स्निग्धश्यामलकान्त्या लिप्ता वियत् यैः ते। स्निग्धश्यामलकान्तिलिप्तवियत, वियत् वियतौ वियत्। वेल्लद्बलाकाः संगच्छमान बलाकपक्षियुक्ताः घनाः मेघाः। पुनः शीकरिणः वाताः। शीकरः नाम सूक्ष्मजलकणः। कुत्रचित् फाल्स् भवति चेत्, जलम् एवं पतति चेत् तत्र सूक्ष्मजलकणः एवं प्रसरति। पुनः वृष्टिकाले, वृष्टिप्रारम्भे सम्प्रति तथा नैव दृश्यते, अथवा अस्मिन् प्रदेशे तथा न स्यात्। अस्माकं प्रदेशे तथा भवति। वृष्टिप्रारम्भः नाम प्रथमं किं भवति? पूर्णतया मेघावरणं भवति।
मेघावरणं यदा भवति तदा प्रायः एकदिनपर्यन्तं दिनद्वयपर्यन्तम् अहोरात्रं किं भवति एवं हिमपातवत् वृष्टिपातः भवति साक्षात् हिमपातवत् दृश्यते ततः परं मन्सून् प्रारम्भः इत्यर्थः मन्सून् प्रारम्भे तथैव भवति मन्सून् प्रारब्धम् इत्यत्र अयं सङ्केतः अन्यथा ढाम्ढूम् भवति ढाम्ढूम् भवति चेत् समीचीना वृष्टिः न भवति प्रभाते मेघडम्बरम् इत्यस्ति खलु तत् वेस्ट् शीकर सूक्ष्मजलकणः लघु लघु जलबिन्दुः शवर् बात् इति इदानीं उच्यते शीकरिणः वाताः शीकरयुक्ताः वाताः सूक्ष्मजलकणयुक्ताः वाताः तेन किं भवति वायुः बहु कूल् भवति अस्माकं प्रदेशे किं भवति यदा वृष्टिः भवति सम्यक् शैत्यम् आरभ्यते यतोहि वायोः धर्मः तादृशः अस्ति वायुः तत्र आर्द्रांशं सम्यक् गृह्णाति वहति अस्मिन् प्रदेशे वायुः आर्द्रांशं न गृह्णाति बहिः वृष्टिः अस्ति चेदपि अन्तः फेन् आवश्यकं भवति अस्माकं प्रदेशे तत् कल्पयितुं न शक्यं यदा वृष्टिर्भवति शैत्यं भवति शैत्यं नाम शीतकाले यावत् तावत् न भवति सायंकाले काचित् वृष्टिः जाता चेत् घर्मकालेपि बहु कूल् अत्र वायोः धर्मः तथा अस्ति आर्द्रांशं न गृह्णाति तस्मात् वायौ शैत्यं न प्रसरति शीकरिणः वाताः शीकरयुक्ताः वाताः पुनः पयोदसुहृदाम् आनन्दकेकाः कलाः इत्यस्ति पयोदसुहृदाम् पयोदः नाम मेघः मेघानां सुहृत् न मेघः सुहृत् पयोदः सुहृत् येषां ते पयोदः मेघः सुहृत् आत्मीयः सुहृत् पयोदः केषाम् आत्मीयः भवति मयूराणां मयूराणाम् आत्मीयः मेघः पयोदः सुहृत् येषां ते पयोद सुहृदां पयोद मित्राणाम् अर्थात् मयूराणां कलाः श्रवण रमणीयाः केकाः केकाः नाम तेषां मयूरस्य पूजितानि पूजनं केकाः इत्युच्यते रघुवंशेऽपि आगतमासीत् केकाः इति आगतमासीत् केकाः शृण्वन्तौ झटिति न स्मर्यते मनोभिरामाः शृण्वन्तौ षड्जसंवादिनीः केकाः केकाः इत्यागच्छति केकाः मनोभिरामाः शृण्वन्तौ स्वन रतनेमि स्वनोन्मुखैः षड्जसंवादिनीः केकाः द्विधा भिन्ना शिखण्डिः पयोदसुहृदां मयूराणां कलाः श्रवण रमणीयाः कलः स्वरः नाम मेलोडियस् स्वरः इत्यर्थः कलः पक्षिणां कलरवः इति उच्यते कलाः आनन्दकेकाः आनन्दपूजितानि
कामं सन्तु। एवं ईदृशः आकाशः वेल्लद्बलाकाः घनाः ये सन्ति ते घनाः तैः आकाशः एवं श्यामलवर्णेन लिप्तः इव भवतु। शीकरिणः वाताः सन्तु। पुनः पयोदमित्राणां कलाः केकाः अपि यथेच्छं सन्तु इत्यर्थः। अर्थात् एते पदार्थाः विरहिणां कामोद्दीपकाः इति उच्यते। कामोद्दीपकाः भवन्ति एते पदार्थाः विरहिणां जनानां। तस्मादेवं कथयति मम कामोद्दीपकाः अंशाः कामं भवन्तु, यथेच्छं भवन्तु, कामं सन्तु। कठोरहृदयः रामः दृढम् अस्मि, सर्वं सहे। अहं कठोरहृदयः, कठिनहृदयवान् अहं रामः दृढम् अस्मि, दृढतया तिष्ठामि इत्यर्थः। सर्वं सहे, यत्किञ्चित् भवतु अहं सहनं करोमि। क्षमा सामर्थ्यं, क्षमा नाम सामर्थ्यम्, एबिलिटी, क्षमा तदेव सहनं। यत्किञ्चित् भवति चेदपि सः स्थितितः न चलति। रामोऽस्मि, सर्वं सहे। वैदेही तु कथं भविष्यति? वैदेही सीता कथं भविष्यति? कथं स्थातुं शक्नुयात् इत्यर्थः। विरह प्रसंगः उत्पन्नः चेत् लङ्कायामपि तथैव स्यात्। वृष्टिकालारम्भे, वृष्टिकालारम्भः एव कामोद्दीपकः इति कविसमयः अस्ति। मेघदूते अस्ति खलु, प्रत्यासन्ने नभसि दयिता जीवितालम्बनार्थं। मेघं दृष्ट्वा एव खलु तथा जातम्। एवं सीतायाः अपि यदि विरहपीडया कामोद्दीपनम् आधिक्येन भवेत् तर्हि कामस्य अन्तिमपरिणामः मरणम् इत्यस्ति। 10 अवस्थाः कामस्य इति। तत्र अन्तिमा अवस्था मरणम्। कामपीडिताः एवं प्रथमं चिन्तयति, पुनः भाषणं त्यजति, अन्यैः साकं मितं वार्षते, स्वयं किमपि मनसि चिन्तयति, पुनः आहारः न रोचते सम्यक्, निद्रात्यागः भवति, रात्रौ निद्रा एव न भवति। एवं भूत्वा सः अन्ते मरणमेव प्राप्नोति। 10 कामावस्थाः सन्ति, मया सम्यक् न स्मर्यन्ते। 10 कामावस्थाः सन्ति, अन्तिमं मरणम्। तत् मनसि कृत्य एषः कथयति वैदेही तु कथं भविष्यति। तो हि रामः कठोरहृदयः। सत्यं, रामः कठोरहृदयः। भवभूतिः वर्णितवान् खलु, वज्रादपि कठोराणि मृदूनि कुसुमादपि। रामस्य हृदयं तादृशमासीत्। यत्र कठोरता आवश्यकी अस्ति तत्र सः कठोरः भवति। यत्र मार्दवेन कार्यं सम्पादनीयं तत्र कुसुमवत् अत्यन्तं मृदुलः भवति। पट्टाभिषेकस्य वेषं धृत्वा पट्टाभिषेकस्य कार्यार्थं, पूजादिकार्यार्थं गन्तुमुद्युक्तः रामः तत्र पितृजनानां वन्दनं पूर्वं कृत्वा गच्छामः इति चिन्तितं वन्दनं कर्तुं गतः, अन्तः गतः। तदा तेन ज्ञातः कलहः अत्र अस्ति, कलहः तेन ज्ञातः। ओ एवं जातं, तर्हि मया वनं गन्तव्यम्। तस्मिन् क्षणे एव ड्रेस् चेञ्ज् कृत्वा गतः। कठोरहृदयः। यदि
हृदये काठिन्यं न भवति तर्हि गन्तुं न शक्यते। रोदनं कुर्वन्ति सर्वे, एतत् कुर्वन्ति सर्वे, मास्तु मास्तु इति कथयन्ति। वयं चेत् किं कुर्मः? एकः गच्छतु इति आर्डर् कृतवान् चेत् अन्ये केचन पार्श्वे स्थिताः ये आगच्छतु किं कथयति? सम्यक् उक्तं त्वया, अहं तिष्ठामि। एवं वयं वदामः। सामान्यतः लोके इत्थं भवति खलु। सत्यं भवता ज्ञातं, सत्यं मम परिस्थितिः त्वया ज्ञाता, सत्यम् अहं तिष्ठामि। एवमुच्यते सामान्यतः। रामः न तादृशः। रामः अश्रुपातं न कृतवान्, दुःखं न प्रकटितवान्, कठोरहृदयः। वनवासं कृतवान्, वने स्थितवान्। वने तत्रापि पुनः अयोध्यातः तत्र किमपि सौधनिर्माणं, प्रतिदिनम् अन्नादीनां तत्र सप्लै इत्यादिकं किमपि नास्ति। यदि सः जीवितुमिच्छति तर्हि वने यत् लभ्यते तदेव भुक्त्वा तिष्ठति। किञ्चित् कल्पयन्तु, वने तिष्ठति, किं खादति? कीदृशं जीवनं? कठोरहृदयः अस्ति, तदपि तथैव स्वीकरोति। तस्मात् रामोऽस्मि कठोरहृदयः रामः, सामान्यः न इति वदति। कठोरहृदयो रामः। रामायणं पठन्ति जनाः, किं कुर्वन्ति? ओ रामः वनं गच्छति, गच्छति, वने एवं कृतवान्, तस्य सीरियस्नेस् गृह्णन्ति। एव वर्गे मया उच्यते, रामो वनं गच्छति इति वाक्यं बहु सीरियस् नास्ति वा? बहु सीरियस् अस्ति। भवद्भिः प्रायः चिन्त्यते, प्रतिवारं रामो वनं गच्छति इति लिख्यते। बहु सीरियस् सेण्टेन्स् अस्ति तत्। अस्माभिः मासपर्यन्तं वने स्थातुं न शक्यते। कापि व्यवस्था न भवेत्। गृहादिकं स्वयं निर्माय, आहारादिकं स्वयम् अन्विष्य, स्वयं पाकादिकं कृत्वा तिष्ठेत्। रामो वनं गच्छति इति वाक्यं कामन् सेण्टेन्स् इति भवान् मा गृह्णातु। ऐडियल् अस्ति, माडल्। रामो वनं गच्छति। कठोरहृदयो रामोऽस्मि। पुनः सीता अपहृता, तथापि अस्य किमपि न जातम्। कथञ्चिदाकुञ्चित वेदनारयः अभिनन्दकवी वर्णयति। तस्य काव्यं ततः एव प्रारभ्यते, पञ्चवटीवृत्तान्तः। अभिनन्दकवेः रामचरितम् इति काव्यमस्ति, बहु रमणीयः। वङ्गीयः एव कविः, नवमशतकीयः कविः, बहु रमणीयकाव्यम्। कथञ्चिदाकुञ्चित वेदनारय। वेदना उत्पद्यते चेदपि आकुञ्चिता, तस्य कंट्रोलिंग कृतम्। अत एव कथयति कठोरहृदयः। तो हि बन्धुत्याग, राज्यसिंहासनत्याग, सुखत्यागादि नानात्यागम् एषः सहते। विकारं विना एव स्वीकरोति सः। कठोरहृदयः अहं रामोऽस्मि सर्वं सहे। यत्किञ्चित् भवतु जीवने अहं सहे, सहनं करोमि, किन्तु वैदेही न तादृशी।
वैदेही न तादृशम् अत्र विद्युद्घर्षणेन मेघध्वनिः भवति चेत् सीता भयं प्राप्नोति, बिभ्यति, बिभेति। सीता मृदुला अस्ति, तस्मात् वैदेही तु कथं भविष्यति। वैदेही इति कुतः शब्दः प्रयुज्यते? सीतापर्याये वैदेही इति प्रयोगः किमर्थः? वैदेही विदेहः इति देशः, मिथिलादेशस्य पर्यायशब्दः विदेहदेशः। जनकराजः तत्र राजा आसीत्। विदेहे जाता वैदेही इति अण् प्रत्ययान्तः तत्र भवः इति अण् वैदेही। देशनाम्ना व्यवहारः पूर्वकाले आसीत्। देशनाम्नापि व्यवहारः तथा पाञ्चाली, पुनः पाञ्चाली अस्ति यत् गान्धारी, गान्धारी, नलः नैषधः इत्युच्यते। नैषधः भवतु। उत्तरा उत्तरा न ज्ञायते। वैदर्भी इति दमयन्ती उच्यते। माद्री, मद्रदेशे माद्री। एवं व्यवहारः आसीत्। कदाचित् नाम एव न भवति, तथा उल्लेखः भवति। शबरी इति उल्लेखः रामायणे अस्ति। शबरी, शबर्याः नाम किं? शबरी न, शबरी नाम व्याधस्त्री इत्यर्थः। व्याधस्त्री शबरी। शबरः व्याधः, व्याधस्य स्त्री भवति शबरी, पुंयोगादाख्याया। व्याधस्त्री इत्यर्थः। व्याधस्त्री इत्येव नामकरणं स्यात् स्यात् न ज्ञायते। न ज्ञायते, तत्तु न ज्ञायते। सामान्यतः तथैव शबरी इति तु व्याधस्त्री इत्यर्थः। तस्याः जीवनमपि तथैव अस्ति। वैदेही तु कथं भविष्यति? हः इति उद्गारः, दुःखोद्गारः। हे देवी, देवी केचन सीतां प्रति सम्बोध्य एतदुक्तम् इत्यपि कथयन्ति। पृथिवीं प्रति उक्तम् इति प्रकरणतः भवतां व्याख्याने किमपि अस्ति वा? पृथिवीं प्रति उक्तम्। तथाप्यस्ति, अत्र किमपि नास्ति। हे देवी, हे सीते इत्यपि अर्थः भवति। सर्वं सहे इत्यस्य तथा कृतं तद् न भवति। सर्वं सः इति भूमिः इत्यस्ति, तो रामोऽस्मि सर्वं सहे। सर्वं सहे देवी इति पदसंयोगं भूत्वा भूमिः इत्यपि भवति। यतोहि सीता भूपुत्री भवति। भूपुत्री सीता यदि म्रियते तर्हि पृथिव्याः अपि दुःखं भवति। तस्मात् रामः पृथिवीं प्रति तथा कथयति। प्रकरणतः तथा ज्ञायते। सीतां सम्बोध्यापि उच्यते इत्यपि अस्ति।
हे देवी हे सीते इत्यर्थः। सर्वं सः इति शब्दः भूपर्याये अस्ति। सर्वं सहे इति सम्बोधनं भवति, हे भूमे इति सम्बोधनं भवति। यदा पण्डिताः चमत्कारं कुर्वन्ति, यदा पार्वती परमेश्वरौ इत्यत्र कुर्वन्ति, पार्वती परमेश्वरौ इति कुर्वन्ति। एवं चमत्कारं कुर्वन्ति, पार्वती परमेश्वरौ, रमेश्वरः, पार्वतीपः रमेश्वरः, तो पार्वती परमेश्वरौ। तदा क्लेशः कः इत्युक्ते जगतः न तत्र अत्र नास्ति, दीक्षितपद्ये तज्जातं परस्परतपस्सम्पत् पलायितपरस्परौ प्रपञ्चमातापितरौ इति प्रयोगः अस्ति। मातापितरौ इति प्रयोगेन पार्वती परमेश्वरौ इति अङ्गीकरणीयं भवति, किन्तु अस्मिन् श्लोके पितरौ इति प्रयोगः। तो पितरौ इति शब्दस्य जनकौ इति वक्तुं शक्यं। यदि माता च पिता च पितरौ इति एकशेषसमासः स्वीक्रियते तदा तु क्लेशः अस्ति। माता च पिता च पितरौ इति खलु समासः उच्यते, तदा पार्वतीप रमेश्वरौ इति जादू कुर्वाणाः क्लेशम् अनुभवन्ति। पुनः कालिदासस्य उपमा वाक्यानि भवन्तः सर्वाणि वाक्यानि परिशीलयन्तु। उपमेयभागे शब्दः यस्मिन् लिङ्गे भवति तस्मिन्नेव लिङ्गे उपमा शब्दः अपि भवति, तस्मिन्नेव लिङ्गे। कालिदासस्य निरूपणं तथैव। उपमेयं वर्णनीयं यदस्ति तथैव भवति, तस्मिन्नेव लिङ्गे भवति। पुल्लिङ्गे पुल्लिङ्गे, स्त्रीलिङ्गे स्त्रीलिङ्गे तथैव भवति। तत्स्वारस्य ज्ञापे वागर्थौ इति प्रयोगः अस्ति खलु, तथैव पार्वती परमेश्वरौ, आनुपूर्वेपि तथैव। कालिदासस्य काव्ये भवन्तः परिशीलयन्तु तथैव भवति, अन्येषां कवीनां तथा नास्ति। पार्वती परमेश्वरौ। धीरा भव, धीरा नाम स्थिरः, दृढजनः, स्थिरः धीरः इत्युच्यते। धियं राति इति धीरः इति केचन वदन्ति। धियम् अपि सः सम्यक् संरक्षति, बुद्धिं सम्यक् संरक्षति, स्थिरतया स्थापयति। तथैव धीरस्य भावः धैर्यं। धैर्यं नाम किम्? आपत्स्थितिः उपस्थिता चेदपि सः स्वस्थितितः न विचलति, तस्य धैर्यमस्ति इति वदामः। धीरस्य भावः धैर्यं, धैर्यं स्थैर्यमित्यर्थः। धैर्यमिति शब्दः लोके यः प्रयुज्यते तस्मिन्नेव अर्थे अस्माकं साम्प्रदायिकशब्दः धृतिः इत्यस्ति। धृतिः इति शब्दः प्रयुज्यते। धृतिः क्षमा दमोस्तेयं शौचमिन्द्रिय निग्रहः। धृतिः शब्दः धर्मशास्त्रादि बहुत्र प्रयुज्यते। धारणा इत्यर्थः। तथैव स्थिरतया अवस्थानं धैर्यं। हे देवी धीरा भव, स्थिरा भव इत्यर्थः। सीतां सम्बोध्य रामः उक्तवान्, अथवा पृथिवीं सम्बोध्यापि उक्तवान्। मम किमपि न भवति, कामोद्दीपनेन मम किमपि न भवति, किन्तु सीता कोमला अस्ति इति कारणात् तां प्रति कथयन् अस्ति, किञ्चित् स्थिरा भव, स्थिरा भव, टेन्शन् मा स्वीकरोतु इत्यर्थः। यतोहि इदानीं वृष्टिकालारम्भः जातश्चेत् परिसरः कामोद्दीपकः एव भवति इत्यर्थः। कवीनां समयः तथा।
अत्र किं वर्णयति पश्यामि अत्र अत्यन्त दुःखद सहिष्णुरूपे रामे धर्मिणि लक्ष्ये तस्य एव अतिशयः फलम् सत्यम् अत्र किमस्ति रामोऽस्मि इत्यत्र लक्षणं रामः कथयन्नस्ति अहं रामोऽस्मि इति वदति लोके प्रायः तथा कथयन्ति अहम् अयमस्मि इति कथयति केचन जनाः तथा अस्ति मैत्रः अस्ति इति चिन्तयतु मैत्रः अस्मि मैत्रः किमपि न करोति तथा मूर्खः अयं नास्ति इति स्वयमेव वदन्ति खलु केचन तथा रामोऽस्मि इति कथने दशरथपुत्रः इति सामान्याकारकः अर्थः नास्ति सङ्केतितः अर्थः तु सामान्याकार एव अर्थः रामः दशरथपुत्रः इति सामान्य अर्थः किन्तु राम एव स्वयं रामोऽस्मि इति वदति स्वयं जानन् अहं रामोऽस्मि इति कथयति चेत् अन्याभिप्रायः कोऽप्यस्ति इत्यर्थः अर्थात सीता अपहरण राज्य सिंहासन त्याग राज्य भोगादि त्याग वनवास कष्ट सहनादि नाना दुष्कर कर्मसु अयम अत्यंतं समर्थः तादृशः दृढः अहं रामः तादृशः रामः रामोऽस्मि नाम तथा अर्थः नाना दुःख परंपरा सहिष्णुत्व विशिष्टः रामः तस्मात् लक्षणः भवति तदेव तेन संक्षेपेण उक्तम् अत्र अत्यन्त दुःख सहिष्णुरूपः रामः धर्मी लक्ष्यः भवति अत्यंत दुःख सहिष्णुः यत्किञ्चित् दुःखं भवतु सः सहते सहिष्णुः सहनशीलः सः रामः धर्मी धर्मी नाम पदार्थ द्रव्यम् इत्युक्तं सः लक्ष्यः इदानीं धर्मसहिष्णुषु अपि अत्यन्तम् अयं श्रेष्ठः इति पुनः धर्मीव प्रयोजनरूपेण रामः तर्हि लोके अत्युन्नत सहिष्णुः इति प्रयोजनरूपीयः अर्थः सोऽपि धर्मीरूपी एव तस्य एव अतिशयः फलं रामस्य अतिशयः अत्यन्त उत्कृष्टरामः सहिष्णुषु अपि अत्यन्तम् अयं सहिष्णुः श्रेष्ठः तस्मात् धर्मी लक्ष्यते धर्मीगतत्वेन पुनः द्विधा इति उक्तवान् कदाचित् फलं फलरूपार्थः प्रयोजनरूपार्थः धर्मीरूपेण भवति अर्थात् द्रव्यरूपेण भवति कदाचित् धर्मरूपेण गुणरूपेण भवति इति पूर्वमुक्तवान् संक्षेपेण प्रदर्शयिष्यामि इत्युक्त्वा इदानीम् इमं श्लोकम् उद्धृतवान् अत्र रामः लक्ष्यते अयं धर्मी अस्ति तस्मिन् धर्मिणि पुनः अतिशयः कथञ्चिदपि व्याख्यानं शक्यते सहिष्णुषु अपि अयम् अत्यन्तम् उत्कृष्टः सहिष्णुः इत्यर्थः तर्हि धर्मः फलरूपेण कुत्र दृश्यते धर्मी तु दृष्टः धर्मः कुत्र दृश्यते वर्णयति गङ्गायाम् उद्घोषः गङ्गायाम् उद्घोषः बहु सिम्पल् उदाहरणं जातं सिम्पल् एव आवश्यकम् गङ्गायां घोषः इत्यत्र तटे
शीतत्वपावनत्वरूपधर्मस्य अतिशयः फलम्। शीतत्वपावनत्वादिधर्माः प्रयोजनरूपेण लभ्यन्ते इति अस्माभिः पूर्वं पठितमासीत्। गङ्गायां कोशः, गङ्गातीरे घोषः इत्युक्ते गङ्गानिष्ठाः शीतत्वपावनत्वादयः धर्माः तत्र घोषेऽपि प्रतीयन्ते। तर्हि शीतत्वं पावनत्वम् इत्यादयः धर्माः फलरूपेण लभ्यन्ते। सत्यम्। कुत्रचित् धर्मी फलरूपेण दृश्यते लक्षणायां, क्वचित् स्थले धर्मः फलरूपेण दृश्यते। दिङ्मात्रं यथा इति सः उक्तवान् पूर्वम्। शीतत्वपावनत्वरूपधर्मस्य अतिशयः फलं तदेवं लक्षणाभेदाश्चत्वारिंशन्मता। सत्यम्। 32 प्रकाराः तदा उत्पन्नाः। इदानीं धर्मधर्मिकतत्वेन न तथा न जातम्। एवं न जातम्। एवं 40 इत्यस्ति खलु। रूढौ 8 फले 32। सत्यं मया उक्तं सम्यक् अस्ति। रूढिमूललक्षणायाम् 8 प्रकाराः, प्रयोजनमूललक्षणायां 32 प्रकाराः, आहत्य 40 प्रकाराः। किञ्च पुनः भेदः अस्ति। पदवाक्यगतत्वेन प्रत्येकं तापि द्विधा 40 प्रकाराः लक्षणाः उक्ताः, ताः अपि पदगतत्वेन वाक्यगतत्वेन च पुनः द्विधा भवन्ति। तर्हि आहत्य 80 प्रकाराः लक्षणाः। बहु फास्ट् इदानीं गतं। क्रिकेट् मध्ये यदा फिनिशिंग भवति बहु फास्ट् भवति। अन्ते 4 6 6 6 विन् इति भवति। पूर्वं तथा न। पूर्वम् एवं फटुक् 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 तत्र तथैव 40 प्रकाराः आगताः झटिति 80 समाप्तम्। अनन्तरोक्ताः 40 भेदाः ताः इति कारिकायाम् उक्तं। ताः अपि द्विधा। सा ते ताः द्विधा। काः? अनन्तरोक्ताः 40 भेदाः। सम्प्रति उक्ताः 40 भेदाः। तत्र पदगतत्वेन यथा गङ्गायां कोशः, पदगतत्वेन सम्यगुदाहरणं गङ्गायां घोषः। केवलं गङ्गाशब्दे लक्षणा अस्ति। गङ्गायां घोषः इत्यत्र गङ्गायां घोषः अस्ति इति पूर्णं वाक्यं। तत्र घोषः अस्ति इत्यत्र लक्षणा अस्ति। केवलं गङ्गाशब्दे लक्षणा अस्ति। गङ्गाशब्दस्य मुख्यार्थः एव बाध्यते। घोषस्यापि अस्ति इति शब्दस्यापि मुख्यार्थबाधः नास्ति। तस्मात् पदगता लक्षण। उपकृतं बहु तत्र किमुच्यते इत्यादिषु वाक्यगता लक्षण। तद् बहु अस्वारस्यमस्ति। एवं न लक्षणा कदाचिदपि वाक्यगता न भवति। कथं भवति? अभिधा वाक्यगता भवति वा? अभिधा न भवति, लक्षणापि न भवति। तो हि प्रतिशब्दम् अभिधा भिन्ना चेत् प्रतिशब्दं भिन्नाम् अभिधाम् अनुसृत्य भिन्ना लक्षणापि सम्भवेत् खलु। अभिधा तुच्छभूता लक्षणा। लक्षणायाः कारणमपि तथैव मुख्यस्य अर्थस्य बाधः स्यात्, पुनः तत्सम्बद्धः अर्थः एव लक्ष्यते, यः कश्चन न अर्थः। तस्मात् तत्तद्वाच्यार्थाः भिन्नाः, भिन्नवाचार्थत्वेन भिन्नभिन्नसम्बन्धेन भिन्नाः लक्ष्यार्थाः एव लभ्यन्ते। प्रतिशब्दम् अभिधा भिन्ना, तथा एव प्रतिशब्दं लक्षणा भिन्ना भवति। वाक्यगता लक्षणा इति कल्पना एव सम्यक् न। उपकृतं बहु तत्र किमुच्यते इत्यत्र किमस्ति? श्लोकः अस्ति,
तस्मिन् श्लोके बहुषु शब्देषु लक्षणा अस्ति। बहुषु शब्देषु उपकृतम् अपकृतम् इत्यर्थः। तत्र किमुच्यते? तत्र सुजनता प्रथिता भवता परं भवता सज्जनत्वं प्रदर्शितम् इत्युक्तं, दुर्जनत्वम् इत्यर्थः, लक्ष्यार्थः। विदधतीदृशमेव सदा सखे इत्थमेव सर्वदा कुर्वाणः भवान् शरदः शशताम् आस्व बहुकालपर्यन्तं तिष्ठतु नाम भवान् शीघ्रं मरणं गच्छति चेत् लोके सौख्यं भवति इत्यर्थः। यतोहि पापिष्टः दीर्घायुः इति लोकोक्तिः अस्ति। पापिष्टः भवति दीर्घायुः, अत्यन्तं श्रेष्ठः भवति अल्पायुः भवति। शङ्कराचार्यः, विवेकानन्दस्वामिनः किञ्चित् कालपर्यन्तं स्थित्वा गच्छति। सुभाषचन्द्र बसु किञ्चित् कालं स्थित्वा गतः। पापी दीर्घायुः इत्युच्यते। तर्हि पापं कृत्वा अहं दीर्घकालपर्यन्तं तिष्ठतु। एवं 80 प्रकारा लक्षणा, 80 प्रकारा लक्षणायाः परिवारः महान् अस्ति। चीनादेशवत् जनसंख्या महती अस्ति। परं व्यञ्जनम्। श्वः शाकुन्तलवर्गः अस्ति खलु, वर्गः विवेकानंद एतत् पोस् एतत्